तुंड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। विश्वविख्यातस्य मुंबई महानगरस्य मध्ये स्थिते सोमय्या विद्याविहारे सर्वेषां हार्दं स्वागतम्। केंद्रीय संस्कृत विश्वविद्यालयस्य कजे सोमय्या परिसरः अस्मिन्नेव विद्यासंकुले राराज्यते। अस्माकं परिसरस्य मुख्यं भवनं प्रविशामः, यत्र निदेशकप्रकोष्ठः कार्यालयश्च। प्रविशामः वयम् अधुना निदेशकप्रकोष्ठम्। अस्माकं परिसरस्य निदेशकाः सन्ति आचार्याः लक्ष्मीनिवासपाण्डेवर्याः। केन्द्रीयसंस्कृतविश्वविद्यालयस्य कजे सोमय्या परिसरे स्वागतम्। मुम्बादेवी नाम्ना प्रख्यातायां मुम्बैनगर्यां भगवतः सिद्धिविनायकस्य प्राप्तानुग्रहोऽयं परिसरः सोमय्या विद्याविहार ट्रस्ट् इत्यस्य शिक्षासङ्कुले अवस्थितो वर्तते। अधिकद्विसहस्रतमे वर्षे अस्य परिसरस्य प्रारम्भः जातः। ततः प्रभृति सोमय्या ट्रस्ट् जनानां महत् योगदानं साहाय्यं च अस्य परिसरस्य कृते वर्तते। अस्मिन् परिसरे छात्राः हाईस्कूल परीक्षोत्तीर्णां भूत्वा प्राक्शास्त्री, ततः परं स्नातकस्तरे शास्त्री, स्नातकोत्तरस्तरे आचार्यकक्षासु अध्ययनार्थम् आगच्छन्ति, अथ च बीएड शिक्षाशास्त्रीकक्षायां पीएचडी इति विद्यावारिधि कृते अपि छात्राः आगच्छन्ति। स्नातकस्तरे आधुनिकविषयाः हिन्दी, मराठी, राजनीतिविज्ञानं, कम्प्यूटर् सैन्स्, शारीरिकशिक्षा, पर्यावरण विज्ञानं चेति अस्ति। तथैव शास्त्रीयविषयेषु व्याकरणशास्त्रं, ज्योतिषशास्त्रं, साहित्यं च। पुनश्च छात्राणां सर्वाङ्गीणविकासार्थम् अत्र योगशिक्षा, शारीरिकशिक्षा, तथैव शास्त्रीयप्रतियोगिताः, सांस्कृतिककार्यक्रमाः, वाग्वर्धिनीपरिषदः, अन्यान्यपरिषदः तत्र सञ्चाल्यन्ते। तेषां माध्यमेन छात्राणां विकासः भवति। एते छात्राः न केवलं महाराष्ट्रतः अपि तु विभिन्नराज्येभ्यः आगच्छन्ति, तथैव अध्यापकाः अपि महता उत्साहेन परिश्रमशीलाः विभिन्नराज्येभ्यः समागत्य अत्र पाठयन्तः सन्ति। अस्य परिसरे च संस्कृतविज्ञानकेन्द्रम् इत्यप्यस्ति। मुम्बैनगर्यां विभिन्नवैज्ञानिकसंस्थाः टाटा इन्स्टिट्यूट् आफ् सोशल् सैन्सेस्, अथ च IIT, फिल्म् उद्योग विज्ञापनजगत्, अन्यान्यसंस्थाः सन्ति। तैः सह मिलित्वा मल्टिडिसिप्लिनरी शिक्षादानार्थम् उत्तमस्थानम् अत्र अस्ति। अतः नूतनशिक्षानीत्यनुसारम् अत्र नूतनविषयाः अपि आगच्छन्तः सन्ति। एतैः सर्वैरपि मिलित्वा एतेषां सर्वेषाम् आधुनिकविषयाणां सहयोगेन अत्र वयं न केवलं शास्त्रीयविषयेषु अध्यापनं सम्यक् रूपेण साधयितुं शक्नुमः, अपि तु आधुनिकवैज्ञानिकविषयेषु अपि कर्तुं शक्नुमः। इत्थम् अयं परिसरः दिनदिनं प्रगतिशीलः भूत्वा अवश्यमेव सर्वेभ्यः आदर्शभूतं भविष्यति इति अस्माकं विश्वासः, सङ्कल्पश्च। कार्यालयेस्मिन् कार्यरताः अनुभागाधिकारिणः, इतरे च कर्मचारिणः अत्र द्रष्टुं शक्यन्ते, सश्रद्धं स्वकार्यं कुर्वन्तः दृश्यन्ते।
अस्माकं परिसरस्य केन्द्रीय ग्रंथालय भवनमिदं। अस्मिन् ग्रंथालये अनेकेषां शास्त्राणां ग्रंथाः सन्ति। छात्राः सश्रद्धं विविध शास्त्राणां ग्रंथान् पठन्ति। मैं डॉक्टर रंजीत कुमार सिंह राजनीति विज्ञान का प्राध्यापक हूं और ग्रंथालय का प्रभारी हूं। यहां विभिन्न विषयों के 12,000 पुस्तकें हैं जो बारकोड किया गया है जिसका, और ये पूरे 12 परिसर से ही ग्रंथालय जुड़ा हुआ है। इसमें बच्चे इसका लाभान्वित होते हैं। विभिन्न पत्रिकाएँ पेपर विषयों के आते हैं, विभिन्न भाषाओं के आते हैं और बच्चे यहाँ पढ़ते हैं, उसका लाभ उठाते हैं। और ये हमारा ई ग्रंथालय का सुविधा है जहाँ से बच्चे आकर देख सकते हैं और इसका सर्च कर जो है जो भी पुस्तक है इसमें से हम देखकर लाभ उठा सकते हैं। सुन्दरोयं सोमय्या परिसरः वर्तते। अत्र हरितवृक्षैः परिपूर्णः परिसरः आह्लादं सर्वेषां जनयति। वयमधुना अस्माकं परिसरस्य शैक्षणिकभवनं चाणक्यनामभवनं प्रविशामः। प्रधानद्वारे भगवतां मूर्तयः दर्शनं यच्छन्ति। ऊर्ध्वोद्वाहक यंत्रमाध्यमेन वयम् अस्माकं शैक्षणिक भवनं प्रविशामः। सर्वविध क्रियाकलापाः अस्मिन् भवने एव प्रचलन्ति। विभिन्न विद्याशाखाः अत्र सन्ति। प्रथमं ज्योतिषशास्त्र विद्याशाखां प्रविशामः। अस्माकं प्राध्यापकाः न केवलं कक्षासु पाठयन्ति अपि च ज्योतिषशास्त्रस्य प्रायोगिकरूपेण उद्यानेपि अत्र पाठयन्ति। अस्माकं परिसरे नक्षत्रोद्यानं वर्तते। अद्य वयं नक्षत्रस्य विषये पठामः। तत्र अस्माभिः पूर्वतनकक्षायाम् एव तत्र चर्चिताः सन्ति सप्तविंशतिनक्षत्राणां प्रभावः अस्माकं मानवजीवने कथं वर्तते इति। अद्य प्रत्येकं नक्षत्रस्य तत्र वनस्पतीनां विषये अद्य चर्चां कुर्मः। भरणीनक्षत्रस्य आम्ला इति वनस्पति वर्तते। आम्लकम् इति संस्कृतभाषया उच्यते। तत्र किमर्थम् इति भरणीनक्षत्रस्य अधिपतिः वर्तते शुक्रः। शुक्रस्य दोषशमनार्थं किं च तस्य अशुभत्वनाशनार्थं च आम्लफलस्य प्रयोगः अस्माभिः कर्तुं शक्यते। आम्लकं वृक्षः तत्र वर्तते। एवमेव प्रकारेण तत्र सप्तविंशतिनक्षत्राणां वनस्पतयः अत्र समारोपिताः सन्ति। अधुना वयं व्याकरणविभागं प्रविशामः।
साहित्य विभागे छात्राः सश्रद्धं पठन्ति। शास्त्रैः सह आधुनिक विषयान् अपि छात्राः सुष्ठु अधिगच्छन्ति। आपने देखा कोई भी अंतरराष्ट्रीय घटना चक्र जब उदित होता है अस्माकं परिसरस्य विशिष्ट विद्याशाखा शिक्षाशास्त्र विद्याशाखा वर्तते। परिसरेस्मिन् शिक्षाशास्त्र छात्राः सश्रद्धं प्रतिदिनं कक्षायां अध्ययनं कुर्वन्ति। अध्यापकाश्च उत्तमतया स्वस्व विषयं बोधयन्ति। वेस्ट हो जाएगा, मतलब किसी भारत सरकार का विकास के लिए भी नहीं हो रहा है और वो लड़का का विकास के लिए भी नहीं हो रहा है, तो पैसा क्या हो रहा है? अपन ये हो रहा है। अहम् मम कार्यम् शिक्षाशास्त्री कक्षायां मनोविज्ञान प्रयोगः इति प्रायोगिक कार्यं विशिष्टं वर्तते। अस्माकं छात्राः विभिन्न प्रयोगाणां माध्यमेन मनोविज्ञानस्य अध्ययनं कुर्वन्ति। संगणक प्रयोगशालायाः साहाय्येन अस्माकं संस्कृत छात्राः संगणक कार्येपि निष्णाताः सन्ति। योगासन पठवः अपि अस्माकं छात्राः प्रतिवर्षं विभिन्न पुरस्कारान् प्राप्नुवन्ति। उत्तमतया योग प्रशिक्षणं अस्माकं परिसरे भवति। परिसरेस्मिन् विद्यते चतुरङ्गक्रीडायाः विशिष्टं स्थानम्।
अस्माकं छात्राणां सर्वांगीण विकासाय सर्वविध सौलभ्यानि प्रकल्पितानि। अभिनन्द्यन्ते सर्वेपि छात्राः ये च विभिन्नस्पर्धासु भागग्रहणं कृत्वा पुरस्कारान् प्राप्य अस्माकं परिसरस्य कीर्तिपताकाम् उत्तोलितवन्तः। स्वर्णपदकेन, रजतपदकेन, कांस्यपदकेन च सभाजिताः बहवः छात्राः। विद्या विहार न्यासाय वयं कृतज्ञतां निवेदयामः, यतः अस्माकं छात्राणां सर्वांगीण विकासाय सर्वविध सौलभ्यानि प्रकल्पितानि। छात्राणां शास्त्र ज्ञानवर्धनाय शास्त्रार्थ सभा अत्र प्रचलति। वाग्वर्दिनी परिषद सभा च छात्राणां वाक् कौशल वर्धनाय सदा प्रेरयति। संस्कृत शास्त्राणां संदर्भे छात्राः भाषणं करिष्यन्ति। प्रथमं आहोयामि प्राजक्ता पेंडसे इति शास्त्री छात्राम्। अकुह विसर्जनीयानां कंठः, इचुयशानां तालु, ऋटुरसानां मूर्धा, लिदुलसानां दन्तः, उपपद्मानीयानां मोष्ठौ, यमगणनानां नासिका च। ए दैतोः कंठतालु, ओ दौतोः कंठोष्ठं, वकारस्य दन्तोष्ठं, जिह्वामूलीयस्य जिह्वामूलं, नासिका अनुस्वारस्य। यत्नो द्विधा, आभ्यन्तरो बाह्यश्च, आद्यश्चतुर्धा, स्पृष्टेश स्पृष्टे विवृत संवृत भेदात्, तत्र स्पृष्टं प्रयतनं स्पर्शानां, इशस्पृष्टमन्तस्थानां, विवृतं ऊष्मणां स्वराणां च। नमो नमः, मम नाम आदर्शकुमार महापात्रः, शिक्षाशास्त्री प्रथम वर्षीय छात्रः। किं भवद्भिर्कदाचित् विचारितं यत् यस्य देशस्य मानवाः स्वकीयं सामुज्ज्वलं चारित्रिकं शिक्षाम् अपरेभ्यः व्यतरन् यद् वर्णयता महाराजेन मनुना निगदितम्, एतद्देशप्रसूतस्य सकाशादग्रजन्मनः स्वं स्वं चरित्रं शिक्षेरन् पृथिव्यां सर्वमानवाः। कर्तुरीप्सिततमं कर्म इत्युक्ते कर्तुः इष्टतमं कारकं कर्मसंज्ञं स्यात्। कर्तुः यत् इष्टतमं भवति तदैव कर्मसंज्ञा भवितुम् अर्हति। वाग्वर्धनी सभायां भवन्तः सर्वेपि छात्राः उत्साहेन भागं गृहीतवन्तः, अथ च सर्वेपि अध्यापकाः ये छात्रान् प्रोत्साहितवन्तः, ते सर्वेपि अभिनन्दनीयाः। छात्राश्च स्वस्व मत्यनुसारम् अभ्यासानुसारं च शास्त्राणां चर्चाम् अत्र प्रस्तुतवन्तः, परन्तु इतोपि अग्रे इतोपि उत्साहेन सर्वैः भागः गृहीतव्यः, अथ च सम्यक् रूपेण सन्नाहः कृत्वा आगन्तव्यं, येन सभायाम् अग्रिमवर्षे अग्रिमकार्यक्रमेषु तत्र प्रश्नोत्तरविधिनापि सर्वेषां परीक्षणं भविष्यति। सेवन कार्य में तत् देव
प्रयोजन कार्यमेव संस्कृताय हि कार्यकरणं नित्यजीवन भागभूतं नित्यजीवन भागभूतं प्रकृत्यासुरम्यं विशालं प्रकामं सरिततारहारैललामं निकामं हिमाद्रीललाटे पदे चैव सिन्धु प्रियं भारतं तत् सदा दर्शनीयम् कलाकृतीनां निर्माणप्रशिक्षणं प्राप्य छात्राध्यापकाः प्रतिकृतीः स्वयमेव निर्मान्ति। शिक्षणकार्ये एताः प्रतिकृतयः बहु सहायं कुर्वन्ति। संस्कृत विज्ञान केंद्रमिति मुंबई परिसरस्य विशिष्ट ख्यातिरस्ति। संस्कृत वाङ्मयोल्लसितानि वैज्ञानिकानि नैकानि फलकानि निर्मितानि। तेषां फलकानां प्रदर्शनी अत्र समायोजिता। धन्यवादाः।